ओम श्री नारायणाय नमः। आज आप दिव्य नारायण अथर्व शीर्षम दिव्य स्त्रोत श्रवण करने वाले हैं। भगवान नारायण का यह स्त्रोत भगवान नारायण के चरित्र का वर्णन करता है। भगवान विष्णु भगवान नारायण इस सृष्टि के पालनकर्ता माने जाते हैं और इनके इस स्त्रोत को अथर्व शीर्षम को श्रवण करने से भगवान विष्णु की विशेष कृपा की प्राप्ति होती है। जीवन से समस्त प्रकार की बाधाएं दूर होती हैं, नकारात्मक ऊर्जाएं दूर होती हैं, रोग दोष समस्त प्रकार के कष्ट दूर होते हैं, धन सौभाग्य की प्राप्ति होती है, शत्रुओं पर विजय प्राप्ति होती है और हर प्रकार की रुकावट दूर होती है। खासकर ग्रह बाधा के कारण, पितृ बाधा के कारण होने वाली रुकावटें इस स्त्रोत का पाठ करने से दूर हो जाती है। चलिए सुनते हैं दिव्य नारायण अथर्व शीर्षम, जो कि हमने पूर्ण 5 बार आपको श्रवण करने के लिए उपलब्ध कराया है। भगवान श्री हरि का ध्यान करिए और लगातार इस स्त्रोत को श्रवण करिए। भगवान आपकी हर मनोकामना पूरी करे, हर प्रकार के कष्ट को दूर करे, हर रुकावट का रास्ता आपको जरूर प्रदान करें। सुनते रहिए। ओम नारायणाथर्वशीर्षम्। ओम अथ पुरुषो ह वै नारायणो कामयत प्रजाः सृजीयेति। नारायणात् प्राणोज्जायते मनः शर्वेन्द्रियाणि च। खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी। नारायणात् ब्रह्मा जायते, नारायणाद् रुद्रो जायते, नारायणाद् इन्द्रो जायते, नारायणात् प्रजापतिः प्रजायते, नारायणाद् द्वादशादित्या रुद्रा वसवः शर्वाणि छन्दांसि। नारायणादेव समुत्पद्यन्ते, नारायणात् प्रवर्तन्ते, नारायणे प्रलीयन्ते। एतद्रग्वेदशिरोधीते अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वं च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः। नारायणैवेदं शरवं यदभूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः। शुद्धो देव एको नारायणो न द्वितीयोऽस्ति कश्चित्। य एवं वेद स विष्णुरेव भवति, स विष्णुरेव भवति। एतत् यजुर्वेदशिरोधीते ओमित्यग्रे व्याहरेत नम इति। पश्चात् नारायणे उपरिष्टात् ओमित्येकाक्षरं नम इति। द्वे अक्षरे नारायणायेति पञ्चाक्षराणि। एतद् वै नारायणस्याष्टाक्षरं पदम्। यो ह वै नारायणस्याष्टाक्षरं पदमध्येति प्रभुवः शर्ववायुरेति। विन्दते प्राजापत्यं रायस्पोखं गौपत्यं ततो अमृतत्वमश्नुते, ततो मृतत्वमश्नुत इति। एतत् सामवेदशिरोधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारो मकार इति। सा अनेकधा भवत्तदेतदोमिति। यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात्। ॐ नमो नारायणायेति मन्त्रोपासको वैकुण्ठ भुवनं गमिष्यति। तदितं पुण्डरीकं विज्ञानघनं तस्मात् ताडिदाभमात्रं। ब्रह्माण्यो देवकी पुत्रो ब्रह्माण्यो मधुसूदनः। ब्रह्मण्यः पुण्डरीकाक्षो ब्रह्मण्यो विष्णुरच्युत इति। सर्वभूतस्थमेकं वै नारायणं कारणपुरुषमकारणं परं ब्रह्मोम। एतदथर्वशिरोधीते प्रातरधियानो रात्रिकृतं पापं नाशयति। सायं धियानो दिवस्कृतं पापं नाशयति।
नाशयति तत्सायं प्रातरधीयानः पापो अपापो भवति मध्यं दिनमादित्याभिमुखो अधीयानः पञ्चमः पातकोपपातकात् प्रमुच्यते सर्ववेदपरायण पुण्यं लभते नारायण सायुज्यमवाप्नोति श्रीमन्नारायण सायुज्यमवाप्नोति यैवं वेद इत्युपनिषत् ॐ सहना भवत्तिति शान्तिः शान्तिः सुशान्तिर्भवतु ॐ नारायणाथर्वशीर्षम् ॐ अथ पुरुषो ह वै नारायणो कामयत प्रजाः स्रजीयेति नारायणात् प्राणोज्जायते मनः सर्वेन्द्रियाणि च वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतिः प्रजायते नारायणात् द्वादशादित्या रुद्रा वसवः शर्वाणि छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्रग्वेदशिरोधीते अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वं च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायणैवेदं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणो न द्वितीयोऽस्ति कश्चित् यैवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतत् यजुर्वेदशिरोधीते ओमित्यग्रे व्याहरेत नम इति पश्चात् नारायणे उपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद् वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति प्रभुवः शर्ववायुरेति विन्दते प्राजापत्यं रायष्पोखं गौपत्यं ततो अमृतत्वमश्नुते ततो मृतत्वमश्नुत इति एतत्सामवेदशिरोधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्राणवस्वरूपम् अकार उकारो मकार इति सा अनेकधा भवत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासको वैकुण्ठ भुवनं गमिष्यति तदितं पुण्डरीकं विज्ञानघनं तस्मात् ताडिदाभमात्रं ब्रह्माण्यो देवकी पुत्रो ब्रह्माण्यो मधुसूदनः ब्रह्मण्यः पुण्डरीकाक्षो ब्रह्मण्यो विष्णुरच्युत इति सर्वभूतस्थमेकं वै नारायणं कारणपुरुषमकारणं परं ब्रह्मोम एतदथर्वशिरोधीते प्रातरधीयानुरात्रिकृतं पापं नाशयति सायं धीयानो दिवस्कृतं पापं नाशयति तत्सायं प्रातरधीयानः पापो अपापो भवति मध्यं दिनमादित्याभिमुखो अधीयानः पञ्चमः पातकोपपातकात् प्रमुच्यते
प्रमुच्यते सर्ववेदपरायण पुण्यं लभते नारायण सायुज्यमवाप्नोति श्रीमन्नारायण सायुज्यमवाप्नोति यैवं वेद इत्युपनिषत् ॐ सहना भवत्तिति शान्तिः शान्तिः सुशान्तिर्भवतु ॐ नारायणाथर्वशीर्षम् ॐ अथ पुरुषो ह वै नारायणो कामयत प्रजाः सृजेयेति नारायणात् प्राणोज्जायते मनः सर्वेन्द्रियाणि च वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतिः प्रजायते नारायणात् द्वादशादित्या रुद्रा वसवः शर्वाणि छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्रग्वेदशिरोधीते अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वं च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायणैवेदं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणो न द्वितीयोऽस्ति कश्चित् यैवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतत् यजुर्वेदशिरोधीते ओमित्यग्रे व्याहरेत नम इति पश्चात् नारायणे उपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद् वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति प्रभुवः शर्ववायुरेति विन्दते प्राजापत्यं रायष्पोखं गौपत्यं ततो अमृतत्वमश्नुते ततो मृतत्वमश्नुत इति एतत्सामवेदशिरोधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्राणवस्वरूपम् अकार उकारो मकार इति सा अनेकधा भवत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासको वैकुण्ठ भुवनं गमिष्यति तदितं पुण्डरीकं विज्ञानघनं तस्मात् ताडिदाभमात्रं ब्रह्माण्यो देवकी पुत्रो ब्रह्माण्यो मधुसूदनः ब्रह्मण्यः पुण्डरीकाक्षो ब्रह्मण्यो विष्णुरच्युत इति सर्वभूतस्थमेकं वै नारायणं कारणपुरुषमकारणं परं ब्रह्मोम एतदथर्वशिरोधीते प्रातरधियानो रात्रिकृतं पापं नाशयति सायं धियानो दिवस्कृतं पापं नाशयति तत्सायं प्रातरधियानः पापो अपापो भवति मध्यं दिनमादित्याभिमुखो अधीयानः पञ्चमहापातकोपपातकात् प्रमुच्यते सर्ववेदपरायण पुण्यं लभते नारायण सायुज्यमवाप्नोति श्रीमन्नारायण सायुज्यमवाप्नोति यैवं वेद इत्युपनिषत् ॐ सहना भवत्तिति शान्तिः शान्तिः सुशान्तिर्भवतु ॐ नारायण
सर्वशीर्षम् ॐ अथ पुरुषो ह वै नारायणो कामयत प्रजाः स्रजीयेति नारायणात् प्राणोज्जायते मनः शर्वेन्द्रियाणि च वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतिः प्रजायते नारायणात् द्वादशादित्या रुद्रा वसवः शर्वाणि छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्रग्वेदशिरोधीते अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वं च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायणैवेदं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणो न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतत् यजुर्वेदशिरोधीते ओमित्यग्रे व्याहरेत नम इति पश्चात् नारायणे उपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद् वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति प्रभुवः शर्ववायुरेति विन्दते प्राजापत्यं रायस्पोखं गौपत्यं ततो अमृतत्वमश्नुते ततो मृतत्वमश्नुत इति एतत्सामवेदशिरोधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्राणवस्वरूपम् अकार उकारो मकार इति सा अनेकधा भवत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासको वैकुण्ठ भुवनं गमिष्यति तदितं पुण्डरीकं विज्ञानघनं तस्मात् ताडिदाभमात्रं ब्रह्माण्यो देवकी पुत्रो ब्रह्माण्यो मधुसूदनः ब्रह्मण्यः पुण्डरीकाक्षो ब्रह्मण्यो विष्णुरच्युत इति सर्वभूतस्थमेकं वै नारायणं कारणपुरुषमकारणं परं ब्रह्मोम एतदथर्वशिरोधीते प्रातरधियानो रात्रिकृतं पापं नाशयति सायं धियानो दिवस्कृतं पापं नाशयति तत्सायं प्रातरधियानः पापो अपापो भवति मध्यं दिनमादित्याभिमुखो अधीयानः पञ्चमः पातकोपपातकात् प्रमुच्यते सर्ववेदपरायण पुण्यं लभते नारायण सायुज्यमवाप्नोति श्रीमन्नारायण सायुज्यमवाप्नोति यैवं वेद इत्युपनिषत् ॐ सहना भवत्तिति शान्तिः शान्तिः सुशान्तिर्भवतु ॐ नारायणाथर्वशीर्षम् ॐ अथ पुरुषो ह वै नारायणो कामयत प्रजाः स्रजीयेति नारायणात् प्राणोज्जायते मनः शर्वेन्द्रियाणि च वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी
कारिणी नारायणाद् ब्रह्मा जायते नारायणाद् रुद्रो जायते नारायणाद् इन्द्रो जायते नारायणात् प्रजापतिः प्रजायते नारायणाद् द्वादशादित्या रुद्रा वसवः शरवाणि छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्रग्वेदशिरोधीते अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वं च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायणैवेदं शरवं यदभूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणो न द्वितीयोऽस्ति कश्चित् यैवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतत् यजुर्वेदशिरोधीते ओमित्यग्रे व्याहरेत नम इति पश्चात् नारायणे उपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद् वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति प्रभुवः शरववायुरेति विन्दते प्राजापत्यं रायस्पोखं गौपत्यं ततो अमृतत्वमश्नुते ततो मृतत्वमश्नुत इति एतत्सामवेदशिरोधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्राणवस्वरूपम् अकार उकारो मकार इति सा अनेकधा भवत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासको वैकुण्ठभुवनं गमिष्यति तदितं पुण्डरीकं विज्ञानघनं तस्मात् ताडिदाभमात्रं ब्रह्माण्यो देवकी पुत्रो ब्रह्माण्यो मधुसूदनः ब्रह्मण्यः पुण्डरीकाक्षो ब्रह्मण्यो विष्णुरच्युत इति सर्वभूतस्थमेकं वै नारायणं कारणपुरुषमकारणं परं ब्रह्मोम एतदथर्वशिरोधीते प्रातरधियानो रात्रिकृतं पापं नाशयति सायं धियानो दिवस्कृतं पापं नाशयति तत्सायं प्रातरधियानः पापो अपापो भवति मध्यं दिनमादित्याभिमुखो अधीयानः पञ्चमहापातकोपपातकात् प्रमुच्यते सर्ववेदपरायण पुण्यं लभते नारायण सायुज्यमवाप्नोति श्रीमन्नारायण सायुज्यमवाप्नोति यैवं वेद इत्युपनिषत् ॐ सहना भवत्तिति शान्तिः शान्तिः सुशान्तिर्भवतु।